बले चवयाद प्रभो प्रण श्री राम विरोधरा चा रा, वाघी कपोर को चमचारुनिया देव्या जगदात्मा सा निशे सदे वगणस ते समोहमृदयाम्बिकाखिलवे महर्षि भूद्या पक्ता नता समवता रुभुबनिशन यस्या प्रभा भगवान भगवानों ब्र्मा से नीव बल बल चिकाखिल जगात परे पलनायसा सा शुभ पय क्षमती कौत श्रीस्वया शुक्रोदीना भवने लक्ष्मी पहापात्म कृत धीय हदयेश्य बुद्धि न्त्वानत स्वपरिपालयर् देवेवि स्वारकीं धरणया समरुपमचिन्तमेत किं चातिवेद्यमसुर क्षयकारि भूरे गोता शो दि यसुदे वगणादिकेतु समस्त जगताम दोषे नग्नाय से हरिहरा दिभिराय प्यारा जगदस भो दो म्याकृपा हि परमा प्रकृते समराध्या यस्या समस्त सुरता सुमुदेरणेन तृप्तिं प्रयाति सकले सुमुखे सुदेवे क्तिः तुमतये त्व वा जने स्वधाच य मुक्ते तु रविचित्यमाव्रता त्वं साजिजे सुमिन्दुदे यच याचारा समस्त दोषे विद्या शिषा भगवती परमाहि देवि शब्दात्मिका सुमिव यजसोस्तोदक तव पाठ सामाोद्गार्यथर्वपद पाठवता च सा देवि त्रये भगवति भावनाय सर्वजगत् परमातिदिहान्त्रिदेवी मेधासि देवी विधिदा किल शास्त्रसारसि सा भगवती परमाहि देवी सप्त विकासो विमूल यजुसा निदाय श्रीकेतभारिहृदये ककृदा दिवा सा मो लिकृतां प्रदिष्टा कान्ति कान्तमध्वात्यम्भुतं कांत प्रहित मधुरं रुषताप्तिवाक्त्रम् विलोक्य हस्तसहसा महिषा सुरेण आक्त्रं विलोक्य सहसा महिषा विकुपितं भकटेकराल भृष्टा तु देवि कुपितं भटे कराल मुध्यं च गस्त सकदा शब्दात्मिवीय प्राणासी दुर्ग कृतादिवास दारिद्रदोभयः रणिकात्यजन्या सर्वोप्रकारकरण सदा दचित्त व्र व्रमनं तव देवि सेलं रूपं तति विचेहेत्यमतोल्यमान्ये बि हतेश्च जगतं सुखतं कुर्वन्तु नाम पापं संग्राम सङ्ग्राममृत्युमदिदं दिवि प्राप्तमत्य नूतं महिता हंसि देवे दुर्भु ोरा नरसि यात्रायिणो ते शास्त्रं लोकान् लोकान्न प्राप्त ग्रहितम् वजुदात्मसा घीलोक्यदं तदवदम् भवतु ते स्वहिते सुसादि खड्ग खड्गं प्रभाव सुरदा सुभदातणेन नित्येस्तु दादिवहितं पवमाद्यदाच्य सुलेन पाहिनो देवी पाहि खड्गेन चम्बिगे च्यानि रक्षदाम् प्रतिदिनं चण्डिके कर दक्षिणे शूलस्य तथेश्वरे सोम्यानि यानि रूपाणि त्रैलोक्याः विचर्यन्ते त्राणे जयंदगे ओम करपल्लवा संगिनी देरास्मानम राष्ट्र सर्वत्र कृसीनवा चहा तसादिता देव जगदात्मम तथे ओकरा एता भगवान् कृतानं सर्व किञ्चदे ददा शिष्यदे यद्यतां निहाताम् सस्तु धादे महेशासुरा यदि चाप्यानम् देवा स्वरूपम् महेश्वरे संस्कृता संस्कृता तीतानां परमानदे यस्याम् सर्वव्यादानं श्रोत्रम् समायते तस्य विद्या भवेत्यम् सदात्मनम् रुद्धनम् सत्यनम् भवेश्यादम्बिके इति प्रसादी देवी तथा यथा जगत्याम् भद्रकाली समादि यदा कथिताम् भूपानम् यथा पुरा देवी देवशरीरेभ्यो जगदात्रे पुनश्च कौरी समुद्र यथावधाय वधाय दुष्टधे्यानाम् तथा शम्भनि सम्भयो रक्षणा च लोकानाम्

ओम त्यागह और श्री पुनटन ने हां बताया ने वर्षमा कर दिया ओम महा ओम नमो दिव्य महादिव्य शिवाय सदा नमः नमा प्रकृति भद्राय नियता प्रणकाशमः बस तारा बस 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 भाई बस गुगु नहीं रहेगा देना है बात म् इति मन्त्र हि ज्वालमालिनीं प्रज्लितः घण्टानाथपुरुकम्मः मङ्गलघोषेयारार्दिगम्मः हरि ओम् खं मा

ए तारो पाल बकड़ी मारी में तो मंडा दे तारोड़ी में तो मारिया जो जे ना तूते तारो कमाड़ी हूं तो प्रेम ओ तारो तारे आरती दे माँ खम्मा खम्मा हो कुर्मा कमाड़ी हूं तो प्रेम Ja, Put hara in the heart of the mangalam, mangalam, the mangalam, mangalam, the mangalam, the mangalam, Mangala mangalam, hare Sarva mangal mangalam, the mangalam, the mangalam, the mangalam, the नारायणे नमोऽस्तु ते यानि चानि जपापानि जनमान्ततानि दा तानि सर्वाणि नश्यन्तु प्रदक्षणं पदे पदे पुष्पे हि देवादिवन्दरं हस्ते हि देवादिवन्दरं मह आत्मा सुक्षे कल्याणार्थिं गृह्यत